कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। अद्य वाल्मीकिजयन्ती उपलक्ष्ये संस्कृतभारती दक्षिणकाछाड़ जनपदद्वारा आयोजित आभासीयकार्यक्रमस्य शुभारम्भः दीपमन्त्रेण भविष्यति। इदानीम् अहं दीपमन्त्र उच्चारणार्थं जवादास भगिनीं निवेदयामि। शुभं करोति कल्याणं शत्रुबुद्धिविनाशाय दीपज्योते नमस्ते ज्योते नमस्ते। इदानीं ध्येयमन्त्रस्य उच्चारणं करिष्यति तनुश्री कुर्मी भगिनी। तनुश्री भगिनी। अस्तु, थमन भ्राता ध्येयमन्त्रस्य उच्चारणं करोतु कृपया। मम ध्वनिः श्रूयते वा? आं भगिनि। आम्। ध्येयमन्त्र। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रचाराय निजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन आत्मनम् आहुतं मन्ये वन्दे संस्कृतमातरम्। धन्यवाद। धन्यवादः। नेटवर्क समस्या किञ्चित् अस्ति। इदानीं परिचयं कारयामि। अत्र अद्यतनकार्यक्रमे मुख्य अतिथिरूपे उपस्थितः अस्ति डॉक्टर गोविन्दशर्मा महोदयः असम विश्वविद्यालयस्य संस्कृतविभागस्य अध्यापकः अस्ति। संस्कृतभारत्याः अपि महोदयस्य उपरि दायित्वमस्ति प्रान्तप्रचारप्रमुखरूपेण। अतिरिक्तदायित्वमपि अस्ति पत्राचारप्रमुखरूपे। इतः परम् अस्माकं मध्ये उपस्थितः अस्ति प्रान्तगीताप्रशिक्षणप्रमुखः श्रीमान् नीतूभूषण दास महोदयः व्यक्तिगतजीवने बिन्दुवासिनी विद्यालयस्य शिक्षकः अस्ति। अनन्तरम् अस्माकं मध्ये उपस्थितः अस्ति श्रीमान् कृष्णज्योतिदेव महोदयः पूर्वोत्तरभारतम् इति न्यासस्य सदस्यः अस्ति। तथा
दक्षिण काछाड़ जनपदस्य जिला सम्पर्कप्रमुखः अस्ति। अत्र उपस्थितः अस्ति डॉक्टर शमधानी नाथ महोदया दक्षिण काछाड़ जनपदस्य अध्यक्षा अस्ति। उपस्थिता अस्ति नयना गोस्वामी महोदया अस्माकं दक्षिण काछाड़ जनपदस्य पूर्व प्रशिक्षण प्रमुखा अस्ति। अन्ये ये सन्ति सर्वान् अहम् अत्र स्वागतं करोमि। उपस्थितः अस्ति अस्माकं प्रान्त संगठन मंत्री अनिर्वाण शर्मा महोदयः उपस्थितः अस्ति। अरुन्धति सिन्हा महोदया बेकिरिपार ग्रामस्य पुरातना कार्यकर्त्री एषा महोदया। अन्ये ये सन्ति सर्वान् अपि अहम् अत्र स्वागतं व्यहरामि। इदानीम् अस्माकं कार्यक्रमस्य उद्देश्य व्याख्याकरणार्थं श्रीमान निधुभूषण दास महोदयं निवेदयामि। कृपया अद्यतन कार्यक्रमस्य उद्देश्य अस्माकं पुरतः उपस्थापयतु इति। सर्वेभ्यः नमो नमः। वयं सर्वे प्रतिवर्षम् एव संस्कृतभारती पक्षतः वाल्मीकि जयंती रूपेण वयं पालनं कुर्मः। तदर्थम् एव अद्य एव वयं वाल्मीकि जयंती पालन अवसरे सर्वेषाम् अहं हार्दिकम् अभिनन्दनम् अनन्तरं धन्यवादम् अर्पयामि। वाल्मीकि जयंती अस्माकं संस्कृतभारती भिन्न भिन्न कार्यक्रमं पालयन् अपि वयं कुर्मः। तन्मध्ये वाल्मीकि जयंती अपि एकम् अस्माकम् एक कार्यक्रमः अस्ति। परन्तु वयं सर्वे एतद् ऑफलाइन मध्ये कृतवान् आसम्, परन्तु किञ्चित् असुविधावशात् वयं सर्वे आभासी रूपेण वयं पालनं कुर्वन् अस्मि। वाल्मीकि जयंती अस्माकं हिंदू जनानां मध्ये एक प्रसिद्धम् उत्सवम् इति रूपेण वयं पालनं कुर्मः। महर्षि वाल्मीकि जयंती दिनम् उपलक्ष्ये वाल्मीकि जयंती आश्विन मासस्य पूर्णिमा तिथि मध्ये वयं पालनं कुर्मः। एतत् दिनम् उत्तर भारत मध्ये तत् पर्गत दिवस रूपेण सर्वे जानन्ति एव। वाल्मीकि एव आदिकवि वा प्रथम कवि रूपेण वयं सर्वे जानीमः। किमर्थम् इत्युक्ते वाल्मीकि एव प्रथमं श्लोक आविष्कारं कृतवान्, यत् संस्कृत विषयमुपरि महोदयः भीत् स्थापनं कृतवान्। वाल्मीकि एव हिन्दुधर्मस्य यत् कालजयी महाकाव्य रामायणम् अपि रचनां कृतवान्। प्राचीन कालतः विख्यात बहुगुणसम्पन्न एषः वाल्मीकि सन्यासी रूपेण आसीत्। अपरेषाम् अहं महर्षि वाल्मीकि तस्य सम्पूर्ण जीवनं शिक्षा एवं च मानव जातिं कृते उत्साहरूपेण विभिन्न कार्यमपि कृतवान्। तद् वाल्मीकि व्यापारे अस्माकं मुख्यवक्ता मान्यः डॉक्टर गोविंद शर्मा महोदय इतोपि व्याख्यानं करिष्यति। अहम् अधिकं समयं व्ययं न करोमि। अत्रैव मम संक्षिप्त वचनमेव दत्त्वा अत्रैव विरमामि। जयतु संस्कृतं, जयतु भारतं। नमो नमः।
धन्यवादः महोदय। इतोपि एकः परिचयः अस्ति। अस्माकं पश्चिमकाछाड् जनपदस्य संयोजकः अपि उपस्थितः अस्ति। महोदयम् अपि स्वागतं विहरामि। दीपन् महोदय अस्ति, महोदयम् अपि स्वागतं विहरामि। अन्ये ये सन्ति सर्वान् अपि अहं स्वागतं करोमि पुनः। इदानीं मङ्गलपद्यस्य उच्चारणं करिष्यति सुश्री संचयिता देशर्कार भगिनी। श्रीमती संचयिता। सर्वेभ्यो नमो नमः। हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदश्वामरुतः कृष्णीमातरः शुभं जावानो विदथे खुजग्मयः अग्निजिह्वामनवः सूरचक्षसो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुं सस्तनूभिर्वेशेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रानश्चक्रा जडसन्तनूनाम पुत्रासो जत्र पितरो भवन्ति मानो मध्याडीरिखतायुर्गन्तोः अदितिर्द्योरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातम् अदितिर्ज्वनित्वम् द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः हरिः ॐ मा सुशान्तिर्भवतु। धन्यवादः। वयं सर्वे जानीमः महर्षिणा वाल्मीकिना रचितरामायणे सप्तकाण्डानि सन्ति। सप्तकाण्डेषु 500 सर्गाः सन्ति। बालकाण्डस्य प्रथमसर्गस्य नाम संक्षेपरामायणम्। अद्य वाल्मीकिजयन्ती उपलक्ष्ये वयं तस्य पारायणं कुर्मः। अस्माकम् उच्चारणे दोषाः भवितुम् अर्हति, अतः अहं क्षमां याचयामि। संक्षेपरामायणम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं कोऽनस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञः सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः
कैस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छामहं श्रोतुं परं कौतूहलं हि मे महर्षे तं समर्थोऽसि ज्ञातुमेवं विदं नरं श्रुत्वा चैतत्रिलोकज्ञः वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये तया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवः रामो नाम जनैः श्रुतः नियतात्मा महावीर्य दूतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिवर्हनः विपुलांसो महाबाहो कम्बो ग्रीवो महाहनुः महोरस्को महेश्वासः गूढजत्रुररिन्दमः आजानुबाहुषुशिराः सुललाटस्सु विक्रमः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षः लक्ष्मीवाञ्छोवलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वैश्यसमाधिमान् प्रजापतिसमश्रीमान् धातारी पुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता सस्य धर्मस्य सजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञ धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञ स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधु अदीनात्मा विचक्षणः सर्वदा विगतः सद्भिः समुद्र इव सिन्धुभिः आर्य सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौशल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीरे सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं ज्येष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यो वराज्येन संयुक्तो मेच्छत्प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकेयी पूर्वं दत्तवरा देवी वरमेण मयाचत विवासनं च रामस्य भरतस्याभिषेचनं ससत्यवचनदराज धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथः प्रियं स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्या प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजुगामः स्त्रीहाद् विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यानुगता रामं शशीनं रोहिणी यथा पौरेरनुगतो दूरं पित्रा दशरथेन च शृङ्गवेरपुरे सूतं गङ्गाकूले विसर्जनं
गुहमासाद्धधर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया ते वनेन वनं गत्वा नदीस्थित्वा बहुदकः चित्रकूटमनुप्राप्य वरद्वाजस्य शासनात् रम्भमावसतं कृत्वा रमामाना त्रयः देवगन्धर्वसङ्कर्ष तत्र तेन तसत सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तथा राजा दशरथस्य सर्गं जगाम विनपस्तुतं गते तु तस्मिन् भारतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राजां नेच्छत्र राजां महाबलं स जमागवनं वीरो रामपादप्रसादकं गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातरं रामम् आयुर्भाव पुनस्कृतः तमेव राजा धर्मज्ञ इति रामं वचोर्ब्रवीत् रामोऽपि परो परम रामोऽपि परो मोदा सुखं सुमहायासा न चोच्यत् पितुरादेशात् राज्यं रामो महाबलः पादुके चैष राज्याय न्यसं दत्त्वा पुनः पुनः निवर्तयामानः स तत्र भरतगजः शोकाममनबाष्पैव रामपादापुनःस्पृशन् नन्दीग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भारते श्रीमान् तस्य सन्धु जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनेकाग्रो दण्डकानप्रविवेशः राहुल माइक्रोफोन प्रविश्वयतु महारण्यं रामो राजीवलोचनः विराटं राक्षसं हत्वा सरभङ्गं ददर्शः सुतीक्ष्णं च खगस्तं च अगस्त्वय्या भ्रातरं तथा अगस्त्वय्या वचनाच्चैव जग्रहन्त्रं सरासनं खड्गं परमप्रीतः तोणिचाक्षयसायकौ वसतस्तैः रामैस्व बाणचरैः सह ऋषयेद्वागमन सर्वे तदा यासुरराक्षसान् स तेषां प्रतिज्ञोत्साव राक्षसानां तदा वने प्रतिज्ञातश्च रामेण वधः संहति राक्षसान् ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनतान निवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्या उद्युक्तान् सर्वराक्षसान् परं श्रीरसं चैव दूषं चैव राक्षसं निजज्ञानरणे राम तेषां चैव पदानुगान् वने तस्मिन् निवसता
जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि 14 ततो ज्ञातिवदं श्रुत्वा रावणः क्रुद्धमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमाणः सुवर्षो मारीचेन सह रावणः न विरोधो बलवता समरावणतेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचः तस्याश्रमपदं तदा तेन मायाविना दूरम् अपबाह्य नृपात्मजौ जहार भार्यां रामस्य वृद्धं हत्वा जटायुषं वृद्धं च निहतं दृष्ट्वा गीतां श्रुत्वा च मैथिलीं राघवशोकसन्तप्तः विललापाकुलेन्द्रियः ततस्तेनैव शोकेन वृद्धं दग्ध्वा जटायुषं मार्गमानो वने सीतां राक्षसं सन्ददर्शः कबन्धं नामरूपेण तं घोरदर्शनं तं निहत्य महाबाहु ददाह स्वर्गतश्च सः स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणां धर्मनिपूणाम् अभिगच्छेति राघव सोऽभ्यगच्छन् महातेजः शबरीं शत्रुसूदनः शबर्यापूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं संशद्राम महाबलः आदितस्तद्यथावृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकारसिकं रामेण प्रीतश्च सैव्रग्रीशक्षिकं ततो वानरो राजेन वैरानो कथनं प्रति रामाय वेदितं सर्वं प्रणयातो दुःखितेन च रामेण तदा बालेन बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितः वीर्येण राघव प्रत्यार्थे तु दुन्दुर्वेकायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्समयित्वा महाबाहु प्रेक्षय चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप दशयोजनं विभेद च पुनः सप्तकेन महेशुना गिरिं रसातलचैत्यव जनयन प्रीतं तथा प्रीतमनास्तेन विश्वास्तस्य महाकपिः किष्किन्धां रामसहितो जगाम च गुहां तदा ततो गर्जदरिवराहो सुग्रीवो हेमपिङ्गला तेन तदेन महता निर्जगाम हरीश्वरः अनुमन्य तदा तारां सुग्रीवेण समागतः निजदां च तत्रेण शरेणैकेन राघवः ततः सुग्रीववचनात् तत्त्वा बालिनमहवे सुग्रीवमेव तद्राजे राघवः प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरर्षभः दिशा प्रस्थापयामास दिक्दिक्षुर्जनकात्मजां ततो गृद्धस्य वचनात् सम्पातिर्हनुमान् बली
न विस्तीर्णं प्लुप्लुबे लवणार्णवम् तत्र लङ्कां समासाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गतां निवेदयित्वा विज्ञानं प्रवृत्तिं विनिवेद्य च समाश्वास्य च वेदेहिं मर्दयामास तोरणाम् पञ्चसेनाग्रग्रान् हत्वा सप्त मन्त्रिसुतानपि सुरमक्षं च निष्पिष्य ग्रहणं समुपागमत् अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा पेतामहद्वरात् मर्षयान् राक्षसान् वीरो यान्त्रिणास्तान् यदृच्छय ततो दग्ध्वा पुरीं लङ्कां रीते सीतांश्च मेथिलीं रामया प्रियमख्यातुं पुनरायानमहाकपिः सोऽविगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न्यवेदय्या तवेयात्मा दृष्ट्वा सीतेति तत्त्वतः ततः सुग्रीवसहितो ज्ञात्वा तीरं महोदधिः समुद्रं शोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रः सरितां पतिः समुद्रवचनाच्चैव नलं सेतुमकारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामः सीतामनुप्राप्य परां वीरामुपागमत् तामुवाच ततो रामः परुषं जनसंसदि अमृष्य मानसा सीता विवेश ज्वलनं सति ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्पषाम् कर्मणा तेन महता त्रैलोक्यं सचराचरम् तदेव श्रीगणं तुष्टं राघवस्य महात्मनः बभो रामः सम्प्रशिष्टः पूजितः सर्वदैवतैः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो विज्वलः प्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेन सुहृद्वृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिके रामो हनुमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् सुग्रीवसहितस्तदा पुष्पकं तत्समारोह्य नन्दिग्रामो ययो तदा नन्दिग्रामे जटां हित्वा भातृभिः सहितो नघः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् प्रहृष्टो मुदितो लोकस्तुष्टस्पुष्टस्तु धार्मिकः निरामयो योगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषः क्वचित् नार्यश्च विधवा नित्यं भविष्यन्ति पतिव्रतः न चाक्रीचं भयं किञ्चिन् नाप्सु मज्जन्ति दन्तवः न वातजं भयं किञ्चिन् नापि ज्वरकृतं तथा न चापि शुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदितः सर्वे यथा कृतयुगे तथा अश्वमेधशतैर्दृष्ट्वा तथा बहुसुवर्णकैः गवां कोट्ययुतं दत्त्वा विद्वदभ्यो विधिपूर्वकम् असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशः राजवंशात् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति 10 वर्षसहस्राणि
दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं प्रयास्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः स पुत्रः सगनः प्रीत्य सर्गे महीयते पठन् द्विजो ववृषभध्वमीयान् स्यात् क्षत्रियो भूमिपतित्वमीयान् वणिज्जनः पण्यफलध्वमीयान् जनश्च शूद्रोऽपि महध्वमीयान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे प्रथमः सर्गः। अस्माकम् उच्चारणे बहुत्र दोषाः आसन्, अतः पुनः क्षम्यताम्। इदानीम् अद्यतनकार्यक्रमस्य मुख्यवक्ता महोदयस्य भाषणम् अस्ति, अतः अहं डॉक्टर गोविन्दशर्मा महोदयं निवेदयामि, कृपया अद्यतनविषये अस्माकं पुरतः उपस्थापयतु। उपस्थितेभ्यः सर्वेभ्यः संस्कृतानुरागिणेभ्यः, संस्कृतबान्धवाः अत्र उपस्थिताः सन्ति, तेभ्यः सर्वेभ्यो प्रणम्य आदौ अस्माकम् आदिकवि आचार्य महर्षि वाल्मीकिं प्रणम्य अद्य वयं समवेतः स्मः महर्षि वाल्मीकि जयंती पालनार्थं संस्कृत भारती दक्षिण काछाड़ जनपद द्वारा संगोष्ठी इयम् आयोज्यते। वयं सर्वे जानीमः यद् महर्षि वाल्मीकि न तु केवलं संस्कृत साहित्यस्य अपि तु कस्यापि साहित्यस्य एकः धुरी अस्ति। महोदयस्य जन्मः, महर्षेः जन्मः, महर्षि वाल्मीकेः जन्मविषयेपि तत्र बहु श्रुतयः सन्ति, बहु किंवदन्तयः सन्ति यद् पूर्वं तस्य जन्मः एकः दस्युरूपेण आसन्। सः पूर्वम् एकः दस्युः आसन्। तस्य पूर्वं नाम रत्नाकरः इति। एवं रत्नाकरात् वाल्मीकि पर्यन्तं या च यात्रा विद्यते, सा यात्रा महत्वपूर्णा विद्यते। प्रथमं यः रत्नाकरः, एकः दस्यु रत्नाकरः आसीत्, तस्मात् रत्नाकरात् यच्च वाल्मीकिः स च अभवन् बभूव, स च यात्रा महत्वपूर्णा विद्यते। इतोपि एकः तत्र वाल्मीकिः अपि स वाल्मीकिः कः अस्ति इत्यपि विषये केचन सन्ति प्रश्नाः। एकः आसन् महर्षि कश्यपः, सर्वं जानन्ति एव, महर्षि कश्यपः एवं अदितिः, तयोः नवमपुत्रः वरुणः आसन्। तस्य वरुणस्य एव पुत्रः एकः वाल्मीकिः आसन्। वरुणस्य पुत्रः यच्च कश्यप एवं अदितिः, तयोः पुत्रः नवमपुत्रः आसन् वरुणः। आदित्यः, तस्यैव पुत्रः आसन् आचार्य वाल्मीकिः। तस्य मातृः नाम चर्षणी एवं तस्य भ्रातः आसन् आचार्य भृगु, यस्य विषये तैत्तिरीयोपनिषदि अन्यत्रपि भवन्तः पठितवन्तः एव। तत्र वारुणी विद्या यदा भृगु वल्यां, तैत्तिरीयोपनिषदः भृगुवल्यां तत्र कथापि विद्यते। ब्रह्म विषयिणी तत्र या च जिज्ञासा आसीत्, स च ब्रह्म, तच्च ब्रह्म कः अस्ति तद्विषये यत् प्रतिपादितं, यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यं प्रयन्ति अविशं विशन्ति
तद् विजिज्ञासस्व तद् ब्रह्म यद् यत् तत् तत् प्रतिपादितं तस्यैव भ्राता आसीत् आचार्य वाल्मीकिः इत्यपि एका कथा विद्यते। तस्य अन्यः नाम वाल्मीकिः प्राक् यत् नाम अस्ति तत् नाम वरुणस्य नाम आसीत् प्रचेतः। प्रचेतः इति वरुणस्य नाम और तस्य आपत्यार्थं वरुणस्य अर्थात प्रचेतः आपत्यार्थं तस्य नाम प्राचेतस्। प्राचेतस् इति बभूव। प्राचेतस् इति वाल्मीकिः पूर्वनाम। स च तपः अकरोत्। तपं कृत्वा यस्मिन् समये स च तपस्यायां स च आसन् तत्र तस्य शरीरोपरि यद् मृत्कोटकः अर्थात मृत्पुत्तिका भवति, दीमक यद् टर्माइट यद् भवति तस्य शरीरोपरि सम्पूर्णेऽपि शरीरे मृत्पोटकः अभवन्। स च मृत्पोटकः इति वाल्मीकेः शाब्दिकः अर्थः। वाल्मीकि इत्यस्य अर्थः अस्ति मृत्पोटकस्य गृहं। यच्च दीमक अस्ति, यद् काष्ठादिषु दीमक यद् प्रवर्तते तत् दीमक इत्यस्य यद् गृहम् अस्ति तच्च मृत्कोटकः तस्य गृहं यदस्ति तद् वाल्मीकिः इति शाब्दिकार्थः। तस्मात् तपस्यायां अर्थात् तपसमये तस्य सम्पूर्णेऽपि शरीरे यावत् कालपर्यन्तं स च तपः अकरोत् तस्य सम्पूर्णेऽपि शरीरे तस्य आवरणरूपेण मृत्पोटकः बभूव। मृत्पोटकत्वात् मृत्पोटकस्य गृहत्वात् तस्य नाम वाल्मीकि इति अभवत् इति एकं मतं विद्यते। अन्यस्मिन्नपि यच्च रत्नाकरविषये अहं पूर्वम् उक्तवान्, रत्नाकरविषये अपि तस्य एकः कथा विद्यते यद् कश्चन एकः दस्युः आसन् यस्य नाम रत्नाकरः आसीत्। सः दस्युः कार्ये तस्य प्रवृत्तिः आसीत्। हत्यादि अपि तत्र पापकर्म अपि सः अकरोत्। एवं एकदा महर्षि नारदेन सह तस्य सम्पर्कः अभवत्। एवं यदा सः प्रश्नः अपृच्छत् महर्षि नारदः यद् भवान् एतादृशी कार्यं किमर्थं करोति, तदा तस्य उत्तरमासीत् मम जीवनोपार्जनार्थम् एतदेव मम कार्यम् अस्ति। अहं जीवनोपनार्जनार्थम् अहम् एतत् कार्यं करोमि। एतस्मादेव कार्यात् यत् किमपि तत्र अहं तत्र प्राप्नोमि तस्मादेव मम गृह, मम कुटुम्बः, मम परिवारः इति तेषां सर्वं तत्र चलति। तदा नारदः अपृच्छत् यद् भवान् तु स्वकुटुम्बाय सपरिवाराय भवान् तु एतादृशं पापकर्मणि भवान् करोति, किन्तु पापजनित यत् फलं विद्यते तस्मिन् फले अपि किं भवतः यच्च कुटुम्बाः सन्ति ते भागं ग्रहीष्यन्ति किम्? यच्च पापः भवति, पापजनित यत् फलं विद्यते तस्मिन् फले अपि ते भागग्रहणं करिष्यन्ति किम् इति एकवारं भवान् पृच्छतु। सः गत्वा अपृच्छत्। एवं एतद् पुनः आगत्य सः तस्य मनसि आगतः। एवं यदा सः कुटुम्बाय अपृच्छत् तदा कोऽपि एतादृशं न उक्तवान् यद् वयमपि तत्र पापफलग्रहणे भवतां तत्र सहयोगम् अथवा भागग्रहणं वयं कुर्मः, एतादृशं केनापि न कथितम्। अतो हेतोः तस्मिन्नेव समये तस्य सत्यताविषये, जगत्सत्यविषये तस्य ज्ञानम् अभवत्। एवं नारदमुनिः समीपे यदा गतवान्, नारदमुनिः तत् अकथयत् यद् भगवत् रामस्य ध्यानं करोतु, ब्रह्मणः ध्यानं करोतु, ब्रह्मविषयिणी जिज्ञासां करोतु, ब्रह्मविषयिणी तपं करोतु, ब्रह्मज्ञानार्थं तपः करोतु। सः पुनः तप्यतः। तस्मिन्नेव समयेपि यदा सः तपस्याम् अकरोत् तस्य शरीरे, तस्य सम्पूर्णेऽपि शरीरे पुनः मृत्कोटकः जातः, मृत्पुत्तिका जातः। तस्य गृहमेव, तस्य शरीरः एव तस्य मृत्पोटिकायाः गृहम् अभवत्।
अस्मात् हेतोः तस्य नाम रत्नाकरात् वाल्मीकि इति अभवन् इति कथा द्वयं विद्यते। तस्य जन्म विषये, तस्य जीवन विषये उभयोऽपि तत्र काले। तस्मात् पूर्वं वैदिक पद्यमासीत्, वैदिक काव्यमासीत्, किन्तु लौकिक साहित्ये कापि तादृशी श्लोकाः, कापि तादृशी ग्रन्थाः नासन् यत् कथा सम्यक् रूपेण तत्र कथा प्रवचनेन तत्र से समर्थाः एतादृशी कापि अन्यः ग्रन्थः न विद्यते, न आसीत् तस्मिन् समये। तदा सः रचनाम् अकरोत्। रचनामपि सः एकः तत्र दृश्यं दृष्ट्वा, तत्र एकः निषादः आसीत्, वृक्षे पक्षिणद्वयम् आसीत्, क्रौञ्चः इति नाम्ना पक्षी कश्चित् तत्र कामवशाद् कामवेगे स मिथुनकर्मणि ते प्रवृत्तः आसन्। वृक्षे पक्षिद्वयं तत्र कामवेगे तत्र मिथुनकर्मणि प्रवृत्तः आसन्। तस्मिन्नेव समये निषादः स्वकीयतीरतः, स्वकीयः बाणतः तयोः वधम् अकरोत्। निषादस्य कार्यमेव तत्र सामान्यवधादिकं तत्र निषादस्य कार्यमेव, तस्य तत्र विशेषः नास्ति। निषादस्य सामान्यकार्यमेव तदेव, तत्र वधः करोति सः। किन्तु तत्रापि एकं तत्र विशिष्टदृष्टिः भगवता वाल्मीकिः इति भगवता वाल्मीकेः आसीत्। स च दृष्टिः माध्यमेनैव स तस्य पद्यस्य रचनां तत्र बभूव। स च पद्यमासीत् मा निषाद प्रतिष्ठां त्वमागमः शाश्वती समाः यत् क्रौञ्च मिथुनादेव अवधि काममोहितम् इति प्रथमं तत्र श्लोकः, प्रथमं पद्यमासीत्। तस्मादेव तत्र पुनः सम्पूर्ण रामकथा, रामायणी कथा तेन उक्तम्। वयं जानीमः एव तत्र कूजन्तं राम रामेति मधुरं मधुराक्षरं। तत्र कूजन्तं राम राम इति तत्र सः राम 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 राम, किन्तु तस्य विषयेपि भिन्ना कथा विद्यते। पूर्वमासीत् तस्य प्रवृत्तिः राम इत्यस्मिन् तत्र नासीत्। किमर्थं? स तु दस्युः आसन्, तस्य प्रवृत्ति हत्यायाम् आसन्। अतः नारदेन उक्तम् अथवा कश्चन मुनिना उक्तं यद् भवान् मरा मरा इति जापं करोतु। मरा मरा इति, मरा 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 इति जापं करोतु। तत्र मरा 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 इति जापं कृत्वा कृत्वा तत्र कश्चन सहस्रजापम् इति करणानन्तरं तस्य वचने मरा मरा इत्यस्य स्थाने राम राम, मरा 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 इत्यस्मिन् स्थाने तत्र राम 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 राम, तत्र एकः एव तत्र वाक्यमस्ति। तत्र राम राम इति तद् अभिधा जातः, तस्य ज्ञानं तत्र मनसि ज्ञानं जातः यद् राम राम इति सर्वं विद्यते, रामात् भिन्नं किमपि नास्ति, राम एव सर्वत्र अस्ति। तर्हि राम इति मनसा धिया एव तत्र रामचरितं तस्य रचनां कृतं। रामचरितम् इत्यत्र केवलं न तु केवलं रामस्य चरितम् अथवा समेषां चरितानां, राम अस्ति, तत्र सीता अस्ति, अन्यः अस्ति, तत्र वानराः सन्ति, तेषां सेवकाः सन्ति, तेषां तत्र सखाः सन्ति, मित्राणि सन्ति। तस्य पिता अस्ति, तस्य माता अस्ति, तस्य पत्नी अस्ति, पत्नी कीदृशी भवेत्, तस्य मित्रं कीदृशं भवेत् इत्यादि सर्वं तत्र उल्लिखितं विद्यते। चरितानां तस्य वैशिष्ट्यं विद्यते। प्रत्येकस्य एकस्य चरितस्य तस्य तादृशं विशिष्टवर्णनं तत्र विद्यते रामायणे, वाल्मीकिकृत रामायणे, यद् तस्य सौन्दर्यम् अशेषणीयम्। इत्यपि कथ्यते यद् गायत्री मंत्रे, गायत्री छन्दसि यद् 24 अक्षराः सन्ति, तेषामेव अक्षराणां तत्र विस्तरणं तत्र विद्यते। 24 सहस्रात्मके श्लोके पद्ये वाल्मीकि रामायणे गायत्री मंत्रस्यैव यत् 24 अक्षराणि सन्ति,
तेषाम् अक्षराणां विस्तारः वाल्मीकि रामायणे तत्र दृश्यते इति दृश्यते एव। अथवा तत्र गायत्री मंत्रे यत् तत्सवितुर्तः अन्तिमे तत्र 24 यत् अक्षराणि सन्ति तेषाम् अक्षराणां सम्यक् तत्र विस्तारः तस्य अर्थः अर्थात् तत्र वाल्मीकि रामायणे अस्ति। तस्मादेव रामोपनिषद् इति तत्र बहवः उपनिषदः सन्ति, शताधिकाः उपनिषदः सन्ति, तत्र रामोपनिषदम् अपि विद्यते। तस्यापि वाल्मीकि रामायणमेव तस्य उल्लेखः तत्र विद्यते यद् रामोपनिषदं तत्र राम एव परमतत्त्वं विद्यते। यदा भवद्भिः जानन्ति एव तत्र आचार्य शङ्करः अद्वैतवेदान्तस्य प्रवर्तकः, आचार्य रामानुजः विशिष्टाद्वैतवेदान्तस्य प्रवर्तकः, तथैव रामानन्दाचार्यः इति आनन्दभाष्ये तत्र रामानन्दसम्प्रदायस्य प्रवर्तकः स च आसन्। तस्यैव मूलग्रन्थः वाल्मीकि रामायणमेव। वाल्मीकि रामायणं रामोपनिषदम् अन्यापि उपनिषदः सन्ति, किन्तु रामोपनिषदम् इति मुख्य उपनिषद्रूपेण तेन स्वीकृतमस्ति। तत्रापि संपूर्ण वेदान्तस्य चर्चा, संपूर्णपि तत्र वेदान्त विषयक वाक्यानां विग्रहवाक्यानां तत्र संपूर्ण विद्यते। एवं इति प्रस्थापितं यद् रामः एव परं ब्रह्म परं तत्त्वं श्रीरामः एव, रामे एव सर्वं विलीनः सन्ति, सर्वं तत्र समायाति रामे एव, अर्थात् राम एव परं तत्त्वं विद्यते। रामात् भिन्नं तत्र किमपि नास्ति। रामः एव श्रद्धया अर्पणीयः। रामादिवत् इति वर्तितव्यं, न तु रावणादिवत् इत्यपि कथ्यते। अस्माकम् आचरणं कीदृशं भवेत्? अस्माकम् आचरणं रामादिवत् प्रवर्तितव्यं, रामादिवत् वर्तितव्यम्। अस्माकं यद् व्यवहारः भवति तच्च व्यवहारः रामादिवत् एव भवेत्, रामादिवत् एव वर्तितव्यम्। एवं धर्मविषये तत्र धर्मः किमस्ति? तो धर्मः रामः विग्रहवान् धर्मः, रामः एव साक्षात् रामस्य विग्रहः रामः एव। भगवान् रामः यादृश तत् करोति स एव धर्मः। यस्मिन् स्थितौ तत्र अस्माकं तत्र किं कर्तव्यम् अथवा किं कर्तव्य विमूढः अस्माभिः भवति, तस्मिन् समये अस्माभिः तत्र दर्शनीयं तत्र वाल्मीकि रामायणे एतादृशौ स्थितौ तत्र किं करणेन अथवा किं कर्तव्यं किं करणेन उचितं भवति, तादृशवत् एव तत्र अस्माभिः आचरितव्यं। तद् आचरणम् अस्माभिः तत्र प्रवर्तितव्यं। तो रामादिवत् एव वर्तितव्यं, न तु रावणादिवत् इति कर्तव्यम् इति महर्षि वाल्मीकिः तत्र बहु तत्र प्रदत्तितं। रम्या रामायणी कथा इति सर्वे जानन्ति एव। रामायणस्योपरि तत्र शताधिकानि पुस्तकानि सन्ति। यत् रामायण कथां स्वीकृत्य स च ग्रन्थाः रचिताः सन्ति। वयं जानन्ति एव तत्र आचार्य तुलसीदासेनापि रामचरितमानसः एवं बहु रामायणाः सन्ति। तत्र विदेशेषु अपि तत्र बहु रामायणाः प्रचलिताः सन्ति, बहुविधरामायणः। तेषां समेषां तत्र कथामूलः वाल्मीकि रामायणे एव सन्ति। वाल्मीकि रामायणात् एव तत् कथा ते च स्वीकृताः, एवं स्वकीय रामायणम् इति निर्मितः सन्ति। अर्थात् मूलाधारः मूलग्रन्थः वाल्मीकि रामायणः एव। सहस्राधिकाः शोधाः अभवन्। इतोपि तस्य आवश्यकता अस्ति, इतोपि तस्य अपेक्षा अस्ति यद् इतोपि कार्यं कर्तुं वयं शक्नुमः। यदा इदानीं यद् चलति तत्र इम्पेक्ट् फैक्टर् इत्यादिकं तत्र शोधग्रन्थेषु अथवा यदा तत्र बिब्लोग्राफी इत्यादिकं तत्र दद्मः, तत्र इम्पेक्ट् फैक्टर् किमस्ति अथवा साइटेशन् कीदृशम् अस्ति, कियत्पर्यन्तम् एतस्य ग्रन्थस्य प्रयोगः बिब्लोग्राफी मध्ये तत्र अनेन कृतं। तो यदि पश्यामः चेत् वाल्मीकि रामायणस्य प्रयोगः लक्षाधिकेषु ग्रन्थेषु तत्र वाल्मीकि रामायणस्य प्रयोगः बिब्लोग्राफी रूपेण तत्र अभवत् एव। तस्य साइटेशन् कीदृशम् अस्ति
इति कोऽपि वक्तुमेव न शक्नोति, चिन्तनं कर्तुमपि न शक्नोति। किन्तु अस्माकं तत्र संस्कृतस्य साइटेशन् इत्यादिकं तादृशं नास्ति सिस्टम्, तादृशप्रणाली अस्माभिः तत्र न विकसिताः, अतः सर्वेपि न जानन्ति तस्य विषये। किन्तु वाल्मीकि विषये, वाल्मीकिकृत रामायणस्य विषये तु सर्वेपि परिचिताः सन्ति। एतत् वाल्मीकि रामायणे यच्च प्रतिपादितं रामकथा प्रतिपादितं, स च रामकथा अपि सत्यमेव अस्ति। तस्य बहु तत्र एतावद् विचारधारकाः सन्ति, ये च रामकथा विषये अथवा वाल्मीकि रामायणे कृत रामायणे यद्यद् निगदितं तत् तत्र काल्पनिकं विद्यते अस्ति इति केचन वदन्ति। तेषामपि विरोधः करणीयः। इति रामसेतुः सर्वे जानन्ति एव, कन्याकुमारी तत्र कन्याकुमार्यां रामसेतुः कीदृशम् अस्ति, एवं तस्य सत्यता विषयेपि तत्र अस्माकं यद् ASI अस्ति, आर्कियोलॉजिकल सर्वे ऑफ इंडिया, तेनापि तत्र प्रमाणीकृतं यद् तत्र रामसेतुः आसीत् एव, स च कथा सत्यमस्ति इति सर्वैः तत्र वदेयुः। तेषां विरोधः अपि करणीयः इत्येवं तत्र मम आशयः अस्ति। संस्कृतभारती दक्षिण असम दक्षिण काछाड़ जनपदद्वारा एतादृशी वाल्मीकि जयन्त्याः अनुपालनं क्रियते। तत्कृते ते साधुवादाः, बहु बहु धन्यवादाः यद् मामपि अवसरः प्रदत्तः। बहु बहु धन्यवादः इत्येव उक्त्वा अत्रैव विरमामि। बहु बहु धन्यवादः। धन्यवादः महोदय। इदानीं धन्यवाद ज्ञापनस्य पर्वः अस्ति, अतः अहं शन्धानी महोदयं निवेदयामि धन्यवादं ज्ञापनार्थम्। वाल्मीकि जयन्ती अवसरे अहम् आदौ आदिकवि महर्षि वाल्मीकेः चरणे शतकोटि मम प्रणतिं ज्ञापयामि। सर्वेभ्यो नमो नमः। संस्कृत भारती दक्षिण काछाड़ जनपद द्वारा आयोजिते वाल्मीकि जयंती उत्सवे सर्वान् अहं हार्दिकं धन्यवादं ज्ञापयामि। आदौ अहं सर्वान् विजयादशम्याः शुभाशयं ज्ञापयामि। अत्र प्रथममहं धन्यवादं ज्ञापयामि असम विश्वविद्यालयस्य संस्कृत विभागस्य अध्यापकः तथा संस्कृत भारती दक्षिण आसाम प्रान्तस्य प्रान्तप्रचार प्रमुख तथा पत्राचार प्रमुख मान्यः डॉक्टर गोविंद शर्मा महाभागं प्रति महाभागः तस्य व्यस्त जीवनचर्यातः किञ्चित् समयं निष्कास्य अस्माकं कृते मार्गदर्शनं कृतवान्। अहं जनपद पक्षतः महाभागं बहु बहु धन्यवादं ज्ञापयामि। अत्र उपस्थितो अस्ति प्रान्त संगठन मंत्री मान्यः अनिर्बाण शर्मा महाभागः। अहं महाभागं प्रति मम धन्यवादं ज्ञापयामि। धन्यवादं ज्ञापयामि मान्यः निधुभूषण दास महाभागं प्रति। महाभागः प्रान्त शिक्षण प्रमुखरूपेण दायित्ववन्तः सन्ति। पुनश्च अहं धन्यवादं ज्ञापयामि कृष्णज्योति देव महाभागं अस्माकं दक्षिण काछाड़ जनपदस्य सम्पर्क प्रमुख तथा न्यास सदस्य अस्ति। धन्यवादं ज्ञापयामि पश्चिम काछाड़ जिलायाः संयोजकः मान्यः श्यामदास सिन्हा महाभागं प्रति। धन्यवादं ज्ञापयामि रामकृष्णनगरस्य संस्कृत भारत्याः कार्यकर्ता दीपन्नाथ महाभागं प्रति। पुनः धन्यवादं ज्ञापयामि अस्माकं डिमा हासाव जनपदस्य द्वौ कार्यकर्तारौ मान्यः श्री गणेश जोशी महाभाग तथा सुमन उपाध्याय महाभागं प्रति। धन्यवादं ज्ञापयामि अरुन्धति सिन्हा महाभागं प्रति। अरुन्धति सिन्हा बेकिरपार प्रखंड संयोजिका अस्ति। मम पुनर्धन्यवादं ज्ञापयामि काछाड़ महाविद्यालयस्य संस्कृत विभागस्य अध्यापिका सुश्री नयना गोस्वामी महाभागं। धन्यवादं ज्ञापयामि सुचित्रा दे महाभागा, अस्माकं सुलेखा दास महाभागाः तथा ज्योतिष दत्त महाभागं प्रति। ते तस्य व्यस्त दिनचर्यातः किञ्चित् समयं निष्कास्य अत्र आगतवन्तः।
धन्यवाद मम धन्यवादम् अस्ति बुल्टिपाल् महाभागं प्रति। बुल्टिपाल् त्रिपुरा प्रान्तस्य कार्यकर्त्री अस्ति। पुनः अस्ति पश्चिमबङ्गस्य कार्यकर्ता सायन प्रामाणिक तथा तानिया पाइन। अहं तान् मम जनपदपक्षतः धन्यवादं ज्ञापयामि। धन्यवादम् अर्पयामि निरूपा भगिनी, शताब्दी भगिनी, सुप्रिया भगिनी, सञ्चयिता भगिनी प्रति। पुनश्च धन्यवादार्ह अस्ति देवानन्द भ्राता, अदिति भगिनी, अमृता भगिनीश्च, तनु भगिनी अपि। अहं धन्यवादं ज्ञापयामि मम छात्रः राहुल दास, वृष्टि देवनाथ, पूजा, अनन्या, दीक्षा तथा च अन्ये ये अत्र उपस्थितवन्तः तथा अस्माकं वाल्मीकि जयन्ती अनुष्ठानं सफलतां कृतवन्तः। पुनः अस्ति अस्माकं मानसीनाथ महाभागा, दक्षिण काछाड़ जनपदस्य मन्त्री, यस्य सहयोगं विना अद्यतनीय कार्यक्रमः सफलं न भूयात्। अहं सर्वान् पुनः एकवारम् अस्माकं जिलापक्षतः दक्षिण काछाड़ जनपदपक्षतः पुनरेकवारं धन्यवादं ज्ञापयामि। सर्वेभ्यो नमो नमः। इदानीं तनुश्री कुर्मी भगिनी शान्तिमन्त्रस्य उच्चारणं करिष्यति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। नेट्वर्क् समस्या अपि आसीत्, एतावत् पर्यन्तं सर्वेभ्यो नमो नमः, धन्यवादः, नमो नमः। शुभरात्रि च, सर्वे कुशलाः भवन्तु। सर्वेभ्यः नमो नमः। राम राम, पुनर्मिलामः।